अथ सुन्दरकाण्डे पञ्चमः सर्गः। ततः समध्यम् गतमंशुमन्तम् ज्योत्स्नावितानम् महरुद्वमन्तम् ददर्श धीमान् दिवि भानुमन्तम् गोष्ठे वृषम् मत्तमिव भ्रमन्तम् लोकस्य पापानि विनाशयन्तम् महोदधिम् चापि समेधयन्तम् भूतानि सर्वाणि विराजयन्तम् ददर्श शीतांशुमधाभियान्तम् या भाति लक्ष्मीर्भुवि मन्दरस्था तथा प्रदोषेषु च सागरस्था तथैव तोयेषु च पुष्करस्था रराजसा चारुनिशाकरस्था हंसो यथा राजतपञ्जरस्थः सिंहो यथा मन्दरकन्दरस्थः वीरो यथा गर्वितकुञ्जरस्थः चन्द्रोऽपि बभ्राज तदाम्बरस्थः स्थितः ककुद्मानिव तीक्ष्णशृङ्गः महाचलश्वेतैवोच्चशृङ्गः हस्तीव जाम्बूनरबद्धशृङ्गः रराजचन्द्रः परिपूर्णशृङ्गः विनष्टशीताम्बुतुषारपङ्कः महाग्रहग्राहविनष्टपङ्कः प्रकाशलक्ष्म्याश्रय निर्मलाङ्कः रराजचन्द्रो भगवान् शशाङ्कः शिलातलम् प्राप्य यथा मृगेन्द्रो महारणम् प्राप्य यथा गजेन्द्रः राज्यम् समासाद्य यथा नरेन्द्रः तथा प्रकाशोऽपि रराजचन्द्रः प्रकाशचन्द्रोदय नष्टदोषः प्रवृत्तरक्षपीडिताशदोषः रामाभिरामेरितचित्तदोषः स्वर्गप्रकाशो भगवान् प्रदोषः तन्त्रीस्वराः कर्णसुखाः प्रवृत्ताः स्वपन्तिनार्यः पतिभिः सुवृत्ताः नक्तञ्चराश्चापि तथा प्रवृत्ताः विहर्तुमत्यद्भुतरौद्रवृत्ताः मत्तप्रमत्तानि समाकुलानि तथाश्वभद्रासनसङ्कुलानि वीरस्त्रिया चापि समाकुलानि ददर्श धीमान् सकपिः कुलानि परस्परम् चाधिकमाक्षिपन्ति भुजांश्च पीनानधिनिक्षिपन्ति मत्तप्रलापानधिविक्षिपन्ति मत्तानि चान्योन्यमधिक्षिपन्ति रक्षांसि वक्षांसि च विक्षिपन्ति गात्राणि कान्तासु च विक्षिपन्ति रूपाणि चित्राणि च विक्षिपन्ति दृढानि चापानि च विक्षिपन्ति ददर्श कान्ताश्च समालभञ्चः तथा परास्तत्र पुनः स्वपञ्चः सुरूपवक्त्राश्च तथा हसञ्चः क्रुद्धाः पराश्चापि विनिश्वसन्त्यः महागजैश्चापि तथा नदद्भिः सुपूजितैश्चापि तथा सुसद्भिः रराजवीरैश्च विनिश्वसद्भिः ह्रदो भुजङ्गैरिव निश्वसद्भिः बुद्धिप्रधानान् रुचिराभिधानान् संश्रद्धदानान् जगदप्रधानान् नानाविधानान् रुचिराभिधानान् ददर्श तस्याम् पुरीयादुधानान् ननन्द दृष्ट्वा च तान् स्वरूपान् नानागुणानात्मगुणानुरूपान् विद्योतमानान् सततानुरूपान् ददर्श कांश्चिच्च पुनर्विरूपान् ततो वरार्हात्सु विशुद्धभावाः तेषाम् स्त्रियस्तत्र महानुभावाः प्रियेषु पानेषु च सक्तभावाः ददर्श तारा इव सुप्रभावाः श्रियाज्वलन्ति स्त्रपयोपगूढाः निशीथकाले रमणोपगूढाः ददर्श काश्चित् प्रमदोपगूढाः यथा विहङ्गाः कुसुमोपगूढाः अन्याः पुनर्हन्यतरोपविष्टाः तत्र प्रियाङ्केषु सुखोपविष्टाः भर्तुप्रिया धर्मपरादिविष्टाः ददर्श धीमान् मदनाभिविष्टाः अप्रावृताः काञ्चन राजवर्णाः काश्चित् पराख्यास्तपनीयवर्णाः पुनश्च काश्चित् शशलक्ष्मवर्णाः कान्तप्रहीणा रुचिराङ्गवर्णाः ततः प्रियान् प्राप्य मनोभिरामान् सुप्रीतियुक्ताः प्रसमीक्ष्य रामाः गृहेषु हृष्टाः परमाभिरामाः हरिप्रवीरः स ददर्श रामाः चन्द्रप्रकाशश्च हि वक्त्रमालाः वक्राक्षिपक्ष्माश्च सुनेत्रमालाः विभूषणानाम् च ददर्शमालाः शतक्रदानामिव चारुमालाः न त्वेव सीताम् परमाभिजाताम् पथिस्थिते राजकुले प्रजाताम् लताम् प्रफुल्लामिव साधुजाताम् ददर्श तन्वीम् मनसाभिजाताम् सनातने वर्पणि सन्निविष्टाम्
रामेक्षणाम् ताम् मदनाभिविष्टाम् भर्तुर्मनश्रीमदनुप्रविष्टाम् स्त्रीभ्यो वराभ्यश्च सदा विशिष्टाम् उष्णार्दिताम् सानुधृतास्त्रकण्ठीम् पुरावराहोत्तमनिष्ककण्ठीम् सुजातपक्ष्मामभिरक्तकण्ठीम् वने प्रवृत्ताविव नीलकण्ठीम् अव्यक्तरेखाविव चन्द्ररेखाम् ताम् सुप्रदिग्धाविव हेमरेखाम् शतप्ररूढामिव बाणरेखाम् वायुप्रभिन्नामिव मेघरेखाम् सीतामपश्यन्मनुजेश्वरस्य रामस्य पत्नीम् वरताम् वरस्य बभूव दुःखाभिहतश्चिरस्य लवङ्गमो मन्दैवाचिरस्य इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे 5मः सर्गः। हरिः ओम् तत्सत्।